चतुषष्ठं संभाषणम् लोकहितं करोतु रामलालस्य पत्नी मृतै इति भवती जानातिवा कदा हो, हो। तस्याः किम् अभवत् यः सायंकाले मृतवती तस्याः दिनद्वयतः ज्वरः आसीत् इति

भोः किं कर्तुं शक्नुमः सर्वं दैवलीला ललाट लिखिता रेखा जलजायाह समीपे कति विद्यार्थिनः पठन्ति स्म जलजायाः समीपे चत्वारिंशत् बालिकाः गच्छन्ति स्म सा ताः सुमधुरम् सुललितम् च पाठयति स्म तथापि शुल्कम् अधिकं न स्वीकरोति स्म तादृशाः जनाः इदानीं विरलाः भू किञ्चित् किमपि पाठयित्वा अत्यधिकं स्वीकुर्वन्ति अतः एव सा अधिकां वेदनां विना अनायासं मरणं प्राप्तवती स्यात् सत्यम् ಅತಂತೀ ಯಾವತ್ ಜೀವತಿ ತಾವತ್ ಕರೋತು ಇತಿ.